श्रीगणेशाय नमः विघ्नान्नाशनमे सर्वान्नाशायोपस्थिरान् प्रभो त्वत्प्रसादेन कार्याणि सर्वाणि ह्य करोम्यहं शत्रूणां बुद्धिनाशोऽस्तु मित्राणां हृयं गुरु इति विज्ञाप्य देवेश प्रणमामि पुनः पुनः आखुवाहनसर्पभूषणकञ्जरानु न वागवी गौरिनन्दनस्फूर्तिकारणविघ्ननाशनलाघवी सिद्धिनायकबुद्धिनायकचित्तमन्दिरी साठवा सौख्यकारण दुःखवारण आदिमानसिविनायकमहागणपतिदेवताप्रीत्यर्थम् अष्टोत्तरनामावलीमन्त्रेण यथाशक्ति अर्चनाख्यं कर्म करिष्ये विनायकाय नमः विघ्नराजाय नमः गौरीपुत्राय नमः गणेश्वराय नमः पूताजनमः नमः अव्ययाय नमः पूताय नमः दक्षाध्यक्षाय नमः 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 द्विजप्रियाय अग इन्द्रशिप्रदाय इन्द्रशिप्रदाजनमः नमः सर्वसिद्धिप्रदायकाय नमः शर्वतनयाय नमः शर्वप्रियाय नमः सर्वात्मकाय नमः सृष्टिकर्त्रे नमः देवानिकार्चिताय नमः शिवाय नमः शुद्धाय नमः बुद्धिप्रियाय नमः शान्ताय नमः ब्रह्मचारिणे नमः गजाननाय नमः द्वैमातुराय नमः मुनिस्तुताय नमः भक् रक्तविघ्नविनाशकाय नमः ऐकदन्ताय नमः चतुर्बाहवे नमः शक्तिसंयुताय नमः चतुराय नमः लम्बोदराय नमः शूर्पकर्णाय नमः हेरम्बाय नमः ब्रह्मवित्तमाय नमः कालाय नमः ग्रहपतये नमः कामिने नमः सोमसूर्याविनिलोचनाय नमः पाशाङ्कुशधराय नमः चण्डाय नमः गुणातिताय नमः निरञ्जनाय नमः अकल्मषाय नमः स्वयंसिद्धार्चितपदाय नमः बीचपुरकाय नमः अव्यक्ताय नमः गदिने नमः वरदाय नमः शाश्वताय नमः कृतिने नमः विद्वत्प्रियाय नमः वीतभयाय नमः चक्रिणे नमः इक्षुचापृते नम अब्जोत्पलराय नम श्रीराज नम श्रीहेतवे नम सुतिर्षिताय नम कुद्रीभृते नम जटिने नम चंद्रचूडा नम अमरेश्वराय नम नागयज्ञोपवेति नम श्रीकंठा नम रामचितय नम व्रतिने नम स्थूलकण्ठाय नमः त्रैकलत्रे नमः सामघोषप्रियाय नमः पुरुषोत्तमाय नमः स्थूलतुण्डाय नमः अग्रण्याय नमः ग्रामण्ये नमः गणपाय नमः स्थिराय नमः वृद्धाय नमः सुभगाय नमः शूराय नमः वागीशाय नमः सिद्धैदाय नमः दुर्वाभिल्वप्रियाय नमः कान्ताय नमः पापहारिणे नमः कृतागमाय नमः समाहिताय नमः वक्रतुण्डाय नमः श्रीपदाय नमः सौम्याय नमः भक्तकाङ्क्षितदाय नमः अच्युदाय नमः केवलाय नमः सिद्धाय नमः सच्चिदानन्दविग्रहाय नमः ज्ञानिने नमः मायायुक्ताय नमः दान्ताय नमः ब्रह्मिष्ठाय नमः भयवर्जिताय नमः प्रमद प्रमत्तदैत्यभयदाय नमः व्यक्तमूर्तये नमः अमूर्तकाय नमः समस्तजगदाधाराय नमः वरमूषकवाहनाय नमः हृष्टस्तुताय नमः प्रसन्नात्मने नमः पार्वतीशङ्करोत्सङ्ग खेलनोत्सवलालनाय नमः सर्वसिद्धिप्रदायकाय नमः सिद्धिविनायकस्वामिने नमः अर्चनं समर्पयामि